अथ द्वितीयाध्याये प्रथमः पादः। समर्थः पदविधिः। सुबामन्त्रिते पराङ्गवत् स्वरे। प्राक्कडारात् समासः। सः सुपा। अव्ययी भावः। अव्ययं विभक्ति समीप समृद्धि वृद्धिर्था भावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यांत वचनेषु यथा सादृश्ये यावदवधारणे सुप्रतिनामात्रार्थे अक्षशलाका संख्याः परिणा विभाषाप परिबहिरञ्चवः पंचम्या आङ् मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गुप्रभृतीनि च पारे मध्ये षष्ठ्या वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायां तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं क्तेन खट्वाक्षेपे साम्ये कालाः अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलं कृत्यैरधिकार्थवचने अन्येन व्यञ्जनं भक्ष्येण मिश्रीकरणं चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पंचमी भयेन अपेतापोढमुक्तपतितापत्रस्तैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च ध्वांक्षेण क्षेपे कृत्यैर्ऋणे संज्ञायां क्तेनाहोरात्रावयवाः तत्र क्षेपे पात्रे समितादयश्च पूर्वकालैकसर्वजरत् पुराणनवकेवलाः समानाधिकरणेन दिक्संख्ये संज्ञायां तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वो द्विगुः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्याप्रयोगे विशेषणं विशेष्येण बहुलम् पूर्वापरप्रथमचरमजघन्यसमानमध्यमध्यमवीराश्च श्रेण्यादयः कृतादिभिः तेन नैविशिष्टेनानै सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः वृन्दारकनागकुञ्जरैः पूज्यमानं कतरकतमौ जातिपरिप्रश्ने किं क्षेपे पोटायुवतिस्तोककतिपयघृष्टिधेनुवशावेहद बष्कयणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः प्रशंसावचनैश्च युवा खलतिपलितवलिनजरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारः श्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च। इति द्वितीयाध्याये प्रथमः पादः। अथ द्वितीयाध्याये द्वितीयः पादः। पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे अर्धं नपुंसकं द्वितीय तृतीय चतुर्थ तुर्याण्यन्यतरस्यां प्राप्तापन्ने च द्वितीयया कालाः परिमाणिना नय ईषदकृता षष्ठी याजकादिभिश्च न निर्धारणे पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन क्तेन च पूजायाम् अधिकरणवाचिना च कर्मणि च त्रिजकाभ्यां कर्तरि च नित्यं क्रीडाजीविकयोः कुगतिप्रादयः उपपदमतिं अमैवाव्ययेन तृतीया प्रभृतीन्यन्यतरस्यां क्त्वा च शेषो बहुव्रीहिः अनेकमन्यपदार्थे संख्यया व्ययासन्नादूराधिकसंख्याः संख्येये दिङ्नामान्यन्तराले तत्र तेनेदमिति सरूपे तेन सहेति तुल्ययोगे चार्थे द्वन्द्वः उपसर्जनं पूर्वं राजदन्तादिषु परं द्वन्द्वेघि अजाद्यदन्तम् अल्पाच्तरं सप्तमी विशेषणे बहुव्रीहौ निष्ठा
वाहिताग्न्यादिषु कडाराः कर्मधारये। इति द्वितीयाध्याये द्वितीयः पादः। अथ द्वितीयाध्याये तृतीयः पादः। अनभिहिते कर्मणि द्वितीया तृतीया च होश्छन्दसि अन्तरान्तरेण युक्ते कालाध्वनोरत्यन्तसंयोगे अपवर्गे तृतीया सप्तमी पञ्चम्यौ कारकमध्ये कर्मप्रवचनीययुक्ते द्वितीया यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी पञ्चम्यपाङ् परिभिः प्रतिनिधिप्रतिदाने च यस्मात्। गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायामनध्वनि चतुर्थी सम्प्रदाने क्रियार्थोपपदस्य च कर्मणि स्थानिनः तुमर्थाच्च भाववचनात् नमः स्वस्ति स्वाहा स्वधा लं वषड्योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया सहयुक्ते प्रधाने येनाङ्गविकारः इत्थं भूतलक्षणे संज्ञोन्यतरस्यां कर्मणि हेतौ अकर्तर्यिणे पञ्चमी विभाषा गुणे स्त्रियां षष्ठी हेतुप्रयोगे सर्वनाम्नस्तृतीया च अपादाने पञ्चमी अन्यारादितरर्तेर्दिक्छब्दाञ्चूत्तरपदाजाहियुक्ते षष्ठ्यतसर्थप्रत्ययेन एनपा द्वितीया पृथग् विना नानाभिस्तृतीयान्यतरस्यां करणे च स्तोकाल्पकृच्छ्रकतिपयस्यासत्त्ववचनस्य दूरान्तिकार्थैः षष्ठ्यन्यतरस्यां दूरान्तिकार्थेभ्यो द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणं षष्ठी चानादरे स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च आयुक्तकुशलाभ्यां चासेवायां यतश्च निर्धारणं पञ्चमी विभक्ते साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः प्रसितोत्सुकाभ्यां तृतीया च नक्षत्रे च लुपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा संबोधने च सामन्त्रितम् एकवचनं सम्बुद्धिः षष्ठी शेषे ज्ञोविदर्थस्य करणे अधिगर्थद येषां कर्मणि क्रियः प्रतियत्ने रुजार्थानां भाववचनानामज्वरेः आशिषीनाथः जासिनिप्रहणनाटक्राथपिशां हिंसायां व्यवह्रीपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेष्य ब्रुवोर्हविषो देवतासम्प्रदाने चतुर्थ्यर्थे बहुलं छन्दसि यजेश्च करणे कृत्वर्थप्रयोगे कालेधिकरणे कर्तृकर्मणोः कृति उभयप्राप्तौ कर्मणि क्तस्य च वर्तमाने अधिकरणवाचिनश्च न लोकाव्ययनिष्ठा खलर्थतॄणाम् अकेनोर्भविष्यदाधमण्ययोः कृत्यानां कर्तरि वा तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः। इति द्वितीयाध्याये तृतीयः पादः। अथ द्वितीयाध्याये चतुर्थः पादः। द्विगुरेकवचनं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानां जातिरप्राणिनां विशिष्टलिङ्गो नदीदेशो ग्रामाः क्षुद्रजन्तवः येषां च विरोधः शाश्वतिकः शूद्राणामनिरवसितानां गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यश्ववडवपूर्वापराधरोत्तराणां विप्रतिषिद्धं चानधिकरणवाचि न दधिपय आदीनि अधिकरणैतावत्त्वे च विभाषा समीपे सनपुंसकम् अव्ययीभावश्च तत्पुरुषोऽनैकर्मधारयः संज्ञायां कन्थोऽशीनरेषु उपज्योपक्रमं तदाद्याचिख्यासायां
छाया बाहुल्ये सभा राजा मनुष्य पूर्वा अशाला च विभाषा सेना सुराच्छाया शाला निशानां परवल्लिंगं द्वन्द्व तत्पुरुषयोः पूर्ववदश्व वडवौ हेमंत शिशिरावहो रात्रे च छन्दसि रात्राह्नाहाः पुंसि अपथं नपुंसकम् अर्धर्चाः पुंसि च इदमोन्वादेशेषनुदात्तस्तृतीयादौ एतदस्त्रतसोऽस्त्रतसौ चानुदात्तौ द्वितीयाटौ स्वेनः आर्धधातुके अदो जग्धिर्ल्यप्तिकिति लुङ्सनोर्घस्लृ घयपोश्च बहुलं छन्दसि लिट्यन्यतरस्यां वेयो वैः हनोवधलिङ्गि लुङ्गि च आत्मनेपदेष्वन्यतरस्यां इणो गा लुङि णौगमिरबोधने सनि च इङ्गश्च गाङ्लिटि विभाषा लुङ् लृङ्गोः णौ च संश्चङ्गोः अस्तेर्भूः भ्रुवो वचिः चक्षिङ्गः ख्याय वा लिटि अजेर्व्यघयपोः वा यौ ण्यक्षत्रियार्षयितो यूनि लुगणयोः पैलादिभ्यश्च इयः प्राचां न तौल्वलिभ्यः तद्राजस्य बहुषु तेनैवास्त्रियां यस्कादिभ्यो गोत्रे यययोश्च अत्रि भृगुकुत्सवसिष्ठ गौतमाङ्गिरोभ्यश्च बह्वच इयः प्राच्य भरतेषु न गोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्य कौण्डिन्ययोरगस्तिकुण्डिनच् सुपो धातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः बहुलं छन्दसि यङोचि च जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि गातिस्थाघुपाभूभ्यः सिचः परस्मैपदेषु विभाषा घ्राधेट् तनादिभ्यस्तथासोः मन्त्रे घस ह्वरणश व्रीदहाद् व्रिच्क्री गमिजनिभ्यो लेः आमः अव्ययादाप्सुपः नाव्ययी भावादत्वं त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलं लुटः प्रथमस्य डारौ रसः इति द्वितीयाध्याये चतुर्थः पादः।